अथैकोनषष्टितमः सर्गः। एतदाख्याय तत्सर्वम् हनूमान् मारुतात्मजः भूयः समुपचक्राम वचनम् वक्तुमुत्तरम्। सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया मम च प्रीणितम् मनः। आर्यायाः सदृशम् शीलम् सीतायाः प्लवगर्षभाः तपसा धारयेल्लोकान् क्रुद्धा वा निर्दहेदपि। सर्वथातिप्रकृष्टोऽसौ रावणो राक्षसेश्वरः यस्य ताम् स्पृशतो गात्रम् तपसा न विनाशितम् न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती। जनकस्य सुता कुर्याद्यत्क्रोधकलुषीकृता जाम्बवत्प्रमुखान् सर्वान् अनुज्ञाप्य महाकपीन्। अस्मिन्नेवम् गते कार्ये भवताम् च निवेदिते न्याय्यम् स्पशः वैदेह्या द्रष्टुम् तौ पार्थिवात्मजौ। अहमेकोऽपि पर्याप्तः स राक्षसगणाम् पुरीम् ताम् लङ्काम् तरसा हन्तुम् रावणम् च महाबलम्। किम् पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः कृतास्त्रैः प्लवगैः शक्तैर्भवद्भिर्विजयैषिभिः। अहम् तु रावणम् युद्धे ससैन्यम् सपुरःसरम् सह पुत्रम् वधिष्यामि सहोदरयुतम् युधि। ब्राह्ममस्त्रम् च रौद्रम् च वायव्यम् वारुणम् तथा यदि शक्रजितोऽस्त्राणि दुर्निरीक्ष्याणि संयुगे तान्यहम् निहनिष्यामि विधमिष्यामि राक्षसान्। भवतामभ्यनुज्ञातो विक्रमो मेरुणद्धितम् मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा। देवानपि रणे हन्यात् किम् पुनस्तान्निशाचरान् भवतामननुज्ञातो विक्रमो मेरुणद्धिमाम्। सागरोऽप्यति याद्वेलाम् मन्दरः प्रचलेदपि न जाम्बवन्तम् समरे कम्पयेदरिवाहिनी। सर्वराक्षससङ्घानाम् राक्षसाये च पूर्वजाः अलमेकोऽपि नाशाय वीरो वालिसुतः कपिः। प्लवगस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽप्यवशीर्येत किम् पुनर्युधि राक्षसाः। स देवासुरयक्षेषु गन्धर्वोरगपक्षिषु मैन्दस्य प्रतियोद्धारम् शंस तद्विविदस्य वा। अश्विपुत्रौ महावेगावेतौ प्लवगसत्तमौ एतयोः प्रतियोद्धारम् न पश्यामि रणाजिरे। मयैव निहता लङ्का दग्धा भस्मीकृता पुरी राजमार्गेषु सर्वेषु नाम विश्रावितम् मया। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। अहम् कोसलराजस्य दासः पवनसम्भवः हनूमानिति सर्वत्र नाम विश्रावितम् मया। अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्ताच्छिंशपामूले साध्वी करुणमास्थिता। राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघरेखा परिवृता चन्द्ररेखेव निष्प्रभा। अचिन्तयन्ती वैदेही रावणम् बलदर्पितम् पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी। अनुरक्ता हि वैदेही रामे सर्वात्मना शुभा अनन्यचित्ता रामेण पौलोमीव पुरन्दरे। तदेकवासः संवीता रजोध्वस्ता तथैव च सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः। राक्षसीभिर्विरूपाभिर्दृष्टा हि प्रमदावने एकवेणीधरा दीना भर्तृचिन्तापरायणा। अधः शय्या विवर्णाङ्गी पद्मिनीव हिमोदये रावणाद्विनिवृत्तार्थामर्तव्यकृतनिश्चया। कथञ्चिन्मृगशावाक्षी विश्वासमुपपादिता ततः सम्भाषिता चैव सर्वमर्थम् प्रकाशिता। रामसुग्रीवसख्यम् च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा। यन्न हन्ति दशग्रीवम् समहात्मा दशाननः निमित्तमात्रम् रामस्तु वधे तस्य भविष्यति।
सा प्रकृत्यैव तन्वङ्गी तद्वियोगाच्च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुताम् गता एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यम् तत्सर्वमुपकल्प्यताम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 59तमः सर्गः।